प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयं पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यं। नमः देव्यै। सर्वेभ्यो नमः। सुप्रभातं। प्रियछात्राः, लक्षणायाः विषये बहुभ्यः दिनेभ्यः भवन्तः पठन्तः सन्ति चेदपि इदानीं केचन अंशाः अवशिष्टाः सन्ति। तत्र आचार्येण इतोपि किमपि सूचनीयं वर्तते, तस्मिन् विषये वयम् अद्य ज्ञास्यामः, प्रयत्नं कुर्मः अद्य लक्षणायाः प्रसङ्गं समापयामः इति। तर्हि भवद्भिः इदानीं पर्यन्तं ज्ञातमस्ति षड्विधा लक्षणा भवति। तदनन्तरम् अग्रे व्यङ्ग्यानुसारम् आचार्येण अग्रिमे सूत्रे कथ्यते, एतावत्तु भवद्भिर्ज्ञातमासीत् लक्षणा तेन षड्विधा। अनन्तरं व्यङ्ग्येन सहिता व्यङ्ग्येन रहिता, एवं रूढिलक्षणा कथं भवति, पुनश्च प्रयोजनवती लक्षणा कथं भवति, तत्र कौ भेदौ भवतः, तस्मिन् विषये अग्रे सूत्रं पश्यामः। अत्र पश्यन्तु भवन्तः, अस्मिन् पाठे लिखितं वर्तते। सा च अत्र पाठः समाप्तः आसीत्। लक्षणा तेन षड्विधा आद्यभेदाभ्यां सह। गतकक्षायाम् एतावत् अस्माभिः दृष्टमासीत्, तथा अग्रे एव चलामः। तत्र अग्रे कथ्यते सा च। अत्र सा नाम सा लक्षणा व्यङ्ग्येन रहिता रूढौ सहिता तु प्रयोजने। अर्थात् इदानीम् उपाधिकृतं भेदषट्कं प्रतिपाद्य व्यञ्जनकृतं भेदत्रयं प्रतिपादयति मम्मटः। यत् सा लक्षणा रूढौ अर्थात् प्रसिद्धौ सत्यां व्यङ्ग्यार्थेन रहिता भवति। व्यङ्ग्यरहिता कदा भवति? व्यङ्ग्यार्थेन रहिता यदा सा रूढिलक्षणा भवति, रूढिवशात् भवति, प्रसिद्धिवशात् भवति, तदा तु व्यङ्ग्यार्थेन रहिता भवति। किन्तु प्रयोजने सहिता सा व्यङ्ग्यालक्षणा इति कथ्यते। अतः लक्षणायाः पुनः भेदत्रयं दृश्यते। अव्यङ्ग्यारूढिलक्षणा पुनश्च सव्यङ्ग्यारूढिलक्षणा, तत्रापि गूढव्यङ्ग्या अगूढव्यङ्ग्या च। तस्मिन् विषये अग्रे कथयामः। एषा व्यङ्ग्यसहिता लक्षणा प्रयोजनवती लक्षणा कथ्यते। यत्र व्यङ्ग्यं नास्ति तत्र तु रूढिलक्षणा व्यङ्ग्यरहिता, किन्तु यत्र व्यङ्ग्यं भवति तत्र प्रयोजनवती लक्षणा इति कथ्यते। इदानीं कश्चित् प्रश्नं कुर्यात्, यत् कथं प्रयोजनवत्यां लक्षणायां व्यङ्ग्यत्वनियमः? तर्हि कथ्यते अग्रे किं? प्रयोजनं हि व्यञ्जनव्यापारगम्यमेव। कोई यह पूछे कि ये प्रयोजनवती लक्षणा में व्यङ्ग्यत्व का जो नियम है यह कैसे है, क्यों होता है, तो उसे स्पष्ट करने के लिए कह दिया प्रयोजनं हि व्यञ्जनव्यापारगम्यमेव। यत् प्रयोजनं भवति तस्य प्रतीतिः व्यञ्जनावृत्त्या एव जायते इति। ज्ञातं प्रयोजनस्य अभिव्यक्तिः व्यञ्जनाशब्दशक्त्या एव भवति, न तु अभिधया न तु लक्षणया। भवद्भिर्पूर्वं श्रुतं न गङ्गायां घोषः इत्यत्र शैत्यपावनत्वादिधर्माणां प्रतीतिः व्यञ्जनाव्यापारेणैव जायते, न तु लक्षणावृत्त्या। तस्मिन् विषये अस्माभिः पूर्वमेव चर्चितमासीत् गतकक्षासु। इदानीम् अग्रे पश्यामः। नवदशे सूत्रे किं कथ्यते? तच्च गूढ़म अगूढ़म वा। तच्च नाम व्यङ्ग्यम। जिस व्यङ्ग्य की चर्चा की जा रही है वह व्यङ्ग्य कैसा होता है? दो प्रकार का, या तो गूढ़ या अगूढ़। इदानीं गूढ़म यथा। इदानीं गूढ़ शब्दस्य अर्थं किञ्चित् सूचयामि। गूढ़म अर्थात् सहृदयमात्रवेद्यं। ये सहृदयाः सन्ति, ये काव्यस्य तत्त्वं जानन्ति,
येषां काव्यवासना परिपक्वबुद्धिः भवति ते सहृदयाः कथ्यन्ते। सामान्यजनाः सर्वेपि सहृदयाः भवन्ति इति वयं न वक्तुं शक्नुमः। सर्वेपि काव्यस्य अर्थं ज्ञातुं शक्नुवन्ति, तत् तस्मिन् यत् रसं रसानुभूतिं ते कर्तुं शक्नुवन्ति, तथैव समानरूपेण तथा वयं न वक्तुं शक्नुमः। ये सहृदयाः भवन्ति, येषां बुद्धौ ते संस्काराः वर्तन्ते, ते एव तस्य रसस्य अनुभूतिं कर्तुं शक्नुवन्ति, तस्य काव्यस्य गूढार्थं ज्ञातुं शक्नुवन्ति। ते काव्यवासना परिपक्वबुद्धिजनाः सहृदयाः इति। तर्हि सहृदयजनसंवेद्या अतिगम्भीरा या लक्षणा भवति सा भवति गूढव्यङ्ग्या। तत्र व्यङ्ग्यं कीदृशं भवति? गूढव्यङ्ग्यम् इति। अगूढव्यङ्ग्यं सामान्यजनसंवेद्यम्। अत्र वयम् इदानीम् उदाहरणेन ज्ञास्यामः। यत्र झटिति अर्थबोधो भवेत्, सामान्यानामपि तत्र काव्ये यो अर्थः वर्तते तस्य बोधः भवेत्, तत्र ते रसानुभूतिं कर्तुम् अर्हाः भवेयुः, तर्हि तत्र अगूढव्यङ्ग्यम् इति वयं कथयिष्यामः। पश्यन्तु, उदाहरणेन भवतामपि ज्ञानं भविष्यति कथं गूढव्यङ्ग्यं भवति, कथञ्च अगूढव्यङ्ग्यं भवति। आदौ गूढव्यङ्ग्यस्य उदाहरणं पश्यन्तु। किमुक्तं? मुखं विकसितस्मितं वशितवक्रिमप्रेक्षितं समुच्छलितविभ्रमा गतिरपास्तसंस्थामतिः उरो मुकुलितस्तनं जघनमं सम्बन्धोद्धुरं बतेन्दुवदनातनौ तरुणिमोद्गमो मोदते। अत्र आदौ अन्वयं पश्यन्तु। इन्दुवदनातनौ, चन्द्रमुखी काचित् वर्तते, इन्दुवदनातनौ तरुणिमोद्गमो मोदते। कथं कथं दृश्यते इति सूचितं। मुखं विकसितं स्मितं वशितवक्रिमप्रेक्षितं गतिः समुच्छलितविभ्रमा वशितवक्रिमप्रेक्षितम्। अनन्तरम् उक्तं समुच्छलितविभ्रमा गतिः अपास्तसंस्था मतिः उरो मुकुलितस्तनं जघनम् असम्बन्धोद्धुरं बत। बत हर्षे हर्षाभिव्यक्तिः अनेन पदेन अत्र कृता वर्तते। इदानीम् अर्थं पश्यन्तु। इन्दुवदनायाः, इन्दुवदनायाः अर्थात् यच्चन्द्रमुखी वर्तते तस्याः, तनौ अर्थात् शरीरे, तरुणिमा उद्गमो मोदते। तारुण्यस्य, यौवनस्य आविर्भावो जायते, आविर्भावो मोदते, स्फीतो भवति इति। चन्द्रमुख्याः शरीरे यौवनस्य तारुण्यस्य आविर्भावो जायते, आविर्भावो मोदते, दृश्यते इति। इदानीम् एकमेकं पश्यन्तु। मुखं विकसितस्मितं, विकसितं प्रसृतं स्मितं हास्यविशेषरूपं। ये जनाः नाट्यशास्त्रं पठितवन्तः, दशरूपकं वा पठितवन्तः, ते जानन्ति तत्र हास्यभेदाः कथिताः। तत्र स्मितं हास्यविशेषं भवति। तथा भूतं वक्त्रं मुखं यस्याः दृश्यते, तस्याः चन्द्रमुख्याः युवत्याः मुखं कथं दृश्यते? विकसितं प्रसृतं स्मितं हास्यविशेषरूपं यत्र। तथा अग्रे कथ्यते वशितवक्रिमप्रेक्षितं। वशितः स्वायत्तीकृतः, वक्रत्वं तिर्यग्गामित्वं येन तथा भूतं प्रेक्षितं, तस्य अवलोकनं कथमस्ति? अवलोकेन सा सर्वानपि वशे करोति, तथा अतः तस्याः अवलोकनमेव बहु विशिष्टं वर्तते। अग्रे कथ्यते समुच्छलितविभ्रमा गतिः, तस्याः गतिः, गमनं कथमस्ति? समुच्छलिताः,
निरन्तरम् अतिशयेन प्रादुर्भूतः विभ्रमाः हावविशेषः। अत्रापि नाट्यशास्त्रे हावानां भावानां विषये विशिष्टविवेचनं वर्तते। तर्हि तत्र विभ्रमाणां विषये तत्सर्वमपि उक्तं। तर्हि तस्याः गतिः कथमस्ति? यत्र विभ्रमाः सन्ति, हावविशेषाः सन्ति, तस्याः गमनं तथा दृश्यते। अग्रे कथ्यते अपास्तसंस्थामतिः। तस्याः बुद्धिः कथं दृश्यते? अपास्ता त्यक्ता संस्था अर्थात नियतविषयवर्तित्वं यया त्यक्ता संस्था तथा बुद्धिः तस्याः जायते। तस्याः मतिः कथम् अभवत्? अनेकविषयसञ्चारिणी वर्तते, अतिचञ्चला, तथा तस्याः बुद्धिः दृश्यते। उरोमुकुलितस्तनं मुकुलितौ अर्थात ईषद उन्नतौ मुकुलाकारौ वा स्तनौ यत्र तादृशं वक्षस्थलं तस्याः जायते। अग्रे जघनम् असम्बन्धोद्धुरम् असम्बन्धेन अवयवानां दृढबन्धेन उद्धुरं नाम अत्र विलक्षणरतियोग्यं जघनप्रदेशः तस्याः इति। उरुमूलभागः, जघनं नाम उरुमूलभागः। अथवा कामशास्त्रानुसारम् अत्र रतिबन्धविशेषः तत्र योग्यम् इत्यर्थः अपि भवति। बत अनेन पदेन विस्मयः प्रदर्शितः, हर्षः वा प्रदर्शितः। अर्थात् अहो भाग्येन परमोत्सवस्थानम् उपसम्पन्नं युवजननयनानाम्। यदा एषा युवती दृश्यते तर्हि परमहर्षः जायते इति। अत्र पश्यन्तु, इदानीं भवन्तः अस्य पद्यस्य अर्थं ज्ञातवन्तः। तत्र व्यङ्ग्यं यद् वर्तते तत् गूढमस्ति, सामान्यजनाः ज्ञातुं न शक्नुवन्ति। कथम्? एकमेकमपि यद् उपमानं दत्तमस्ति तत् पश्यन्तु। किं कथितं? मुखं विकसितं स्मितं। विकासः कस्य धर्मः? विकासः पुष्पस्य धर्मः विद्यते, किन्तु स्मितेन तस्य सम्बन्धः अत्र लक्षणया क्रियते। विकसितस्मितं यदुक्तं तर्हि अत्र विकासः पुष्पस्य धर्मः न तु मुखस्य, किन्तु स्मितेन तस्य सम्बन्धः कृतः कया शब्दशक्त्या? लक्षणया शब्दशक्त्या। व्यङ्ग्यं किं? विकसितेति पदेन असङ्कुचितत्वसम्बन्धेन स्मितस्य अतिशयत्वं लक्ष्यते। तत्र मुखगतं सौरभादि प्रयोजनं व्यङ्ग्यं वर्तते। अस्तु, आदौ अस्य पद्यस्य अर्थं किञ्चित् हिन्दीभाषायां सूचयामि, ततः अत्र दर्शयामि कथं गूढ़व्यङ्ग्यम् अत्र वर्तते। कोई सुंदर युवती है, उसे देख करके यह जो सारा वर्णन है किया जा रहा है कि उसके मुख पर जो है वह स्मित हास है, वह हास विकसित हो रहा है, खिल रहा है। तो जो खिलना धर्म है ये पुष्प का धर्म है, न कि मुख का। लेकिन उसका आरोप किया जा रहा है, तो ये लाक्षणिक प्रयोग है। और फिर यहाँ एक प्रयोजन भी है कि उस मुखगत जो सौरभ है, सुगंध है, उसका यहाँ पर उस प्रयोजन को व्यक्त किया जा रहा है। और यहाँ पर ये जो व्यंग्य है ये अत्यंत ही गूढ़ है। इसी तरह आगे देखिए, वशित वक्रिम प्रेक्षितम, उसका जो प्रेक्षण है, उसका जो अवलोकन है, वह इस तरह से है कि वह वशीकरण कर ले रहा है। तो ये जो प्रेक्षित में ये जो धर्म का आरोप किया गया है, वशीकरण, यह चेतन का धर्म है, लेकिन उसका आरोप यहाँ प्रेक्षण में किया गया। तो यहाँ इस प्रेक्षण से जो कार्य हो रहा है, अभिमत विशेष की जो प्रवृत्ति
व्यंजित हो रही है वह व्यंजना के द्वारा हो रही है, और यह जो व्यंग्य है यह अत्यंत ही गूढ़ है। फिर उसकी गति का वर्णन किया गया। समुच्चलित विभ्रमा गति, उसकी जो चलने की शैली है वो ऐसी है कि उसमें उसके जो विभ्रम है, हाव भाव है, वे छलक छलक जा रहे हैं। तो ये जो छलकना है ये कब होता है? किसी द्रव पदार्थ में हम देखते हैं लोक में, जैसे हम कहते हैं कि जल छलक जाएगा घड़े से, अथवा कोई अन्य दुग्ध है, तेल है इत्यादि। तो यहाँ पर उस छलकने रूपी धर्म का जो संबंध जोड़ा गया है गति से, ये लाक्षणिक प्रयोग है। अब यहाँ पर व्यंग्य क्या है? विभ्रमों का बाहुल्य, इतने विभ्रम है कि बिल्कुल छलक छलक जा रहे हैं। और उसमें जो व्यंग्य है वह व्यंग्य है, बस पूर्ण रूप से वह मनोहारिणी है। उसका ये जो मनोहारित्व है यह इसमें व्यंग्य है, जो अत्यंत ही गूढ़ है। लाक्षणिक प्रयोग तक तो व्यक्ति की गति हो सकती है कि उसमें विभ्रमों का बाहुल्य दिखाई दे रहा है, लेकिन उसमें जो उसकी मनोहारिता प्रकट करना चाहता है कवि, वह निश्चित ही एक गूढ़ व्यंग है। उसके बाद कहा उसकी मति के विषय में, अपास्त संस्था मति, उसकी बुद्धि जो है वह कैसी हो गई है? अपास्त संस्था मति, अर्थात उसकी बुद्धि अब मर्यादा का अतिक्रमण कर रही है। अर्थात जब आयु का यह काल होता है, जिस यौवन की यहाँ पर चर्चा की जा रही है, उसमें हम कहते हैं ना कि मति स्थान पे नहीं है, बुद्धि ठिकाने पे नहीं है। तो बस वही बात है कि उसकी जो मति है वह मर्यादा का अतिक्रमण कर रही है। तो यहाँ पर मर्यादा का त्याग रूप जो धर्म है वह चेतन का धर्म है, उसका संबंध दिखलाया गया है मति के साथ में। उससे जो लक्षित हो रहा है वह है उसकी अधीरता। अब उसमें धैर्य नहीं बचा है, क्योंकि यह जो यौवन का प्रभाव उसमें दिखाई दे रहा है, इस कारण से उसकी मति उसके नियंत्रण में नहीं है। अब यहाँ व्यंग्य क्या है? तो यहाँ अनुराग का अतिशय, प्रेम जो है वह पराकाष्ठा पर पहुंच गया है, अनुराग पराकाष्ठा पर है, इसीलिए यह सब प्रभाव दिखाई दे रहे हैं। उसके बाद कहा उरो मुकुलित स्तनम, उसके जो देह यष्टि का यह वर्णन है कि जो उसके वक्षस्थल है वह मुकुलित हो रहे हैं। जिस तरह से यहाँ पुष्प का धर्म है मुकुलित होना, किंतु उसे वक्षस्थल के साथ में, स्तनों के साथ में जो उसका संबंध बताया गया है, तो यहाँ उनका जो है वृद्धि को प्राप्त होना लक्षित है। और जो व्यंग्य है वह है आलिंगन योग्यत्व, अत्यंत गूढ़ व्यंग्य है। और इसी तरह से जघन प्रदेश का भी वर्णन किया गया, तो जो उद्धुरत्व कहा गया है यह रमणीयत्व को लक्षित कर रहा है, और इसमें व्यंजना है कि वह रति योग्य है। और जो यहाँ पर बत प्रयोग किया गया उससे यह हर्ष के भी उत्कर्ष को लक्षित कर रहा है, और उसकी जो स्पृहणीयता है वह व्यंग्य है। तो इस पद्य में आपने देखा कि अत्यंत ही गूढ़ व्यंग जो है वह प्रदर्शित किया गया। तर्हि अवगतम मुखम विकसितम स्मितम, इदानीं भवन्तः वक्तुं समर्थाः स्युः, ज्ञातुं समर्थाः स्युः अत्र किं वक्तुम् इच्छति आचार्यः, कथं व्यङ्ग्यस्य गूढत्वं भवति। मुखं विकसितं स्मितम्, अत्र विकासः पुष्पस्य धर्मः, किन्तु स्मितेन तस्य सम्बन्धः लक्षणाशब्दशक्त्या क्रियते। व्यङ्ग्यमपि ज्ञातं, स्मितस्य अतिशयत्वं लक्ष्यते, पुनश्च मुखगतं सौरभादिप्रयोजनं व्यङ्ग्यम्। किमर्थम् अत्र लक्षणा, किमर्थं व्यञ्जना? स्मिते पुष्पधर्मस्य विकासस्य बाधित्वात् प्रसृते सातिशयत्वे च लक्षणा सौरभादि व्यङ्ग्यम् इति भवद्भिर्ज्ञातव्यम्। अग्रे कथितं वशितवक्रिम प्रेक्षितम्, अत्र वशीकरणस्य चेतनधर्मस्य प्रेक्षिते बाधितत्वात् स्वाधीनत्वे लक्षणा भवति। व्यङ्ग्यं किं? युक्तानुरागित्वम्। वशितम् इत्यनेन
अभिमतविषयप्रवृत्तिरूपसम्बन्धेन स्वाधीनत्वं लक्ष्यते। पुनश्च अनुरागातिशयं व्यङ्ग्यं भवति। समुच्छलितविभ्रमा गतिः। विभ्रमे मूर्त द्रवधर्मस्य ऊर्ध्वगतिविशेषरूपसमुच्छलनस्य बाधितत्वात् बाहुल्यं लक्ष्यते। भवन्तः जानन्ति न, लक्षणायां मुख्यार्थे बाधा भवति, पुनः ततः योगः भवति, पुनश्च रूढी भवतु वा प्रयोजनं भवतु वा, तर्हि अत्र प्रयोजनं वर्तते, मुख्यार्थबाधा कुत्र भवति इति अहं सूचयन्ती अस्मि। पुनः ततः को अर्थः लक्ष्यते इति मया सूच्यते क्रमेण। तर्हि अत्र विभ्रमे मूर्तद्रवधर्मस्य ऊर्ध्वगतिविशेषरूपसमुच्छलनस्य बाधितत्वात् किं लक्ष्यते? विभ्रमाणां बाहुल्यम्। अत्र प्रयोज्यप्रयोजकभावसम्बन्धेन बहुलता लक्ष्यते। व्यङ्ग्यं किं? सकलमनोहारित्वम्। अग्रे अपास्तसंस्थामतिः। मतौ चेतनधर्मस्य मर्यादात्यागस्य बाधितत्वात् अधीरत्वं लक्ष्यते। सा अधीरा जायमाना अस्ति इदानीं युवती। हेतुमद्भावसम्बन्धेन अत्र लक्षणा वर्तते। पूर्वं तु एवं वक्तुं शक्नुमः, पूर्वं मुग्धतया गुरुजनसन्निधौ प्रियतमे अपि अङ्गीकृतमर्यादामति आसीत् तस्याः, किन्तु इदानीं तु मौग्ध्यत्यागात् तथा स्थितिर्नास्ति, अर्थात् अनुरागातिशयो व्यङ्ग्यः इति। अग्रे कथ्यते उरौ मुकुलितस्तनम्। अत्रापि पुष्पधर्मस्य मुकुलितत्वस्य स्तनयोः बाधितत्वात् काठिन्यं लक्ष्यते। व्यङ्ग्यं किम्? आलिङ्गनयोग्यत्वम्। अन्तिमे जघन असम्बन्धोद्धुरम् इति वाक्यम्। अत्र जघने चेतनधर्मस्य उद्धुरत्वस्य बाधितत्वात् उद्धरेति अनेन भारसहनक्षमत्वसम्बन्धेन विलक्षणरतियोग्यत्वं लक्ष्यते। अतिशयरमणीयत्वं व्यङ्ग्यम् इति। तर्हि सर्वत्र पश्यन्तु, लक्ष्यं वर्तते, ततः एकं व्यङ्ग्यमपि वर्तते। अतः अत्र यत् व्यङ्ग्यस्य प्रतीतिर्जायते तु व्यञ्जनया एव, लक्षणया न जायते। लक्षणया तु लक्ष्यार्थस्य प्रतीतिः भवति। पुनश्च अत्र व्यङ्ग्यं कथं वर्तते? अतिगूढं वर्तते। सामान्यजनाः एतावत् न ज्ञातुं शक्नुवन्ति। अन्ते च उक्तं तनौ तरुणिमा उद्गमो मोदते। अत्र यौवनोद्गमे चेतनधर्मस्य मोदस्य बाधितत्वात् उत्कर्षो लक्ष्यते। सम्बन्धः अत्र जन्यजनकभावः। पुनश्च व्यङ्ग्यं किं? यौवनस्य स्पृहणीयत्वम्। तर्हि अवगतं, यथा अत्र गूढव्यङ्ग्यं वर्तते तत्तु सहृदयैरेव ज्ञातुं योग्यं, न तु सामान्यैः। अतः अत्र अस्मिन् पद्ये आचार्येण मम्मटेन गूढव्यङ्ग्यं प्रतिपादितम्। तर्हि अहं चिन्तयामि एतावत् पर्याप्तं वर्तते। गूढव्यङ्ग्यस्य विषये भवन्तः ज्ञातवन्तः। एतस्य उदाहरणं स्मरन्तु। परीक्षायाम् एवमपि पृच्छन्ति यत् एतत् उदाहरणं कीदृशं वर्तते, किमर्थं प्रदत्तम् अस्ति इति। पुनश्च अग्रे वयम् अग्रिमकक्षायाम् अगूढव्यङ्ग्यस्य विषये पश्यामः। अत्रैव अद्य स्थगयामः।